ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमव्यागतो रणम् उपागम्या भ्रवित्रामम् अगस्त्यो भगवान् ऋषिः राम महाबाहो शृणु सनातनम्

समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम् सर्वदेवात्मको हेशः ते भावनः एष देवासुरगणान् लोकान् पातिकबसिभिः ్రహ్మా విష్ణు చ శివస్కంద ప్రజాపతి మహేంద్రోదరదకాలు సోమోహ్య పాం పతి పిత వసవ సాద్యాస్వినో మరుతో మనుయర్వహనీ ప్రజా ప్రాణ ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः कगप्पुषा गभस्तिमान् सुवर्णसदृशो भानु स्वर्णरेतादिवाकरः हरिदस्वः सहस्राक्षि सप्त కిమిన్మన శంభుస్వష్ట మాతాంశసు శిశిరాపనో భాస్కరో రవి అగ్నిగర్భోదితేపుత్రిశిరాసన వ్యోమనాధస్తమో భేది ప్రగస్ సామారగ ണവൃഷ്ടേരപാ മിത്രോ വ്യഞ്ജനീധി പ്ലവംഗമ ആത പേ മണ്ഡലമൃത്യ പങ്കളി സോ മഹാവോദ് നക്ഷത്രഹതാരണ मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मान्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः को पतये धिनाधिपतये नमः जयाय जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांसो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय माताण्डाय नमो नमः ब्रह्मेशानच्युतेसाय सूर्याय नित्यवच्चसे भा पुषे नमः तमोज्ञाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतज्ञाय देवाय ज्योतिषाम् पतये नमः तत्तचामीकराभाय ే విశ్వకర్మే సమస్తమో రవయేసాక్షిణే నాశయతూ తదై సృజతి ప్రభు పేష తపత్ వర్షత్యేష గబస్తిప్ు జాగర్తి భూతూ పరినిష్టిత్ర ఫలం చైోత్రీనా వేదశ కృత క్రతూనా ఫలమే చాని కృత్యాక రవి ప్రభుమాపత్ కరేషు బయూ చీర్తయనవసీద రాఘవ పూజయ స్వై నేకాగ్రో देवदेवम् जगत्पतिम् एतत् त्रिगुणितम् जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणम् त्वम् वदिष्यसि एवमुक्त्वा तदागस्थ्यो जगामा च यदा गतम् एतत् श्रुत्वा नष्टशोको भवत्तदा దారయామాసీతో రాఘవ ప్రియత ఆదిత్యం ప్రేక్ష చూ పరం హర్షమ త్రీరాచిన శుచిర్ భూతీవాన్ రావణం ప్రేక్ష హృష్టాత్మా యుద్ధాయ సముపాగత సన్మయత్న మహత వదేతృవ અથ જગીરવદ નિરીક્ષમનામષ્યમાણ નિશી ચરપી સમક્ષ गणा मद्यगतो वचस्त्व रेति